श्रीनवग्रहस्तोत्रम् जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। श्रीकेतुकवचं धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमुकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। श्रीराहुकवचं राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं
कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैङ्घिकेयं करालास्यं भक्तानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजाङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाढ्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाणङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः रारोग्यमात्मविजयं च हि तत्प्रसादात् जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं
चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमुकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत् राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैङ्घिकेयं करालास्यं भक्तानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजाङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाढ्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाणङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः रारोग्यमात्मविजयं च हि तत्प्रसादात् जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृडालाभं दैत्यानां परमं गुरुं
सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनम् सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमुकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेतिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत् राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैङ्घिकेयं करालास्यं भक्तानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजाङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाढ्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाङ्गानि मे पातु
नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः रारोग्यमात्मविजयं च हि तत्प्रसादात् जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमुकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च
धारणाद्विजयी भवेत्। राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैङ्घिकेयं करालास्यं भक्तानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजाङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाढ्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाणङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः रारोग्यमात्मविजयं च हि तत्प्रसादात् जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजाः पीडास्तस्कराग्निसमुद्भवाः
ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूते न संशयः। धूम्रवर्णं ध्वजाकारं द्विभुजं वरदाङ्गदं चित्राम्बरधरं केतुं चित्रगन्धानुलेपनं वैडूर्याभरणं चैव वैडूर्यमुकुटं फणिं चित्रं कफाधिकरसं मेरुं चैवाप्रदक्षिणं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा देवं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु फालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महोग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। राहुं चतुर्भुजं चर्म शूलखड्गवराङ्गिनं कृष्णाम्बरधरं नीलं कृष्णगन्धानुलेपनं गोमेधिकविभूषं च विचित्रमकुटं फणिं कृष्णसिंहरथारूढं मेरुं चैवाप्रदक्षिणं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैङ्घिकेयं करालास्यं भक्तानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजाङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाढ्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाणङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः रारोग्यमात्मविजयं च हि तत्प्रसादात्। ॐ राहवे नमः।